दशकम् 5 सुद्युम्न कथा जाता सुतेलामनुसप्तमस्य सम्प्रार्थितोऽनेन मुनिर्वसिष्ठः शम्भो कटाक्षेन सुतां कुमारं चक्रे सकालेन बभूव राजा। सुद्युम्न नामा मृगया विहारी गतो हयारूढ इळावृतं सः स्त्रीत्वं पुनः प्राप्य सुतं हिमांशोर्वव्रे पतिं पुत्रमसूतसैषा न्यवेदयत् सा गुरवे वसिष्ठायैषा कदाचिन्निजपुंस्त्वकामं तत्साधनार्थं हरमेव दत्यौ मुनिप्रसन्नस्तमुवाच शम्भुः इळावृतं मा पुरुषः प्रयातु प्रयाति चेत् सोऽस्त्वबला तथैव एवं मया निश्चितमेव सौम्य गौर्या प्रसादाय भवान् प्रियो मे न पक्षभेदोऽत्र ममास्ति गौरी भवां च तृप्तौ भवतां मदीयौ इतः परं तस्य मनोरपत्यं मासं पुमान् स्याद् वनिता च मासम् एवं शिवोक्तेन मनोरपत्यं लब्ध्वा च पुंस्त्वं धरणीं शशास स्त्रीत्वे च हर्म्येषु निनाय कालं जनो न चैनं नृपमभ्यनन्दत् पुरूरवस्यात्मसुधेर्पयित्वा राज्यं विरक्तो वनमेत्य भूपः श्रीनारदात् लब्धनवार्णमन्त्रो भक्त्या सदत्यौ भवतारिणीं त्वां सिंहादिरूढामरुणाब्जनेत्रां त्वां सुप्रसन्नामभिवीक्ष्य नत्वा स्तुत्वा च भक्त्या स्थिरपुंस्त्वमेष लेभेत सायुज्यमवापचान्ते शौर्यं न वीर्यं न च पौरुषं मे नैवास्ति च स्त्री सहजातितिक्षा मूढो न जानाम्यशुभं शुभं च देयं त्वया मे शुभमेव मातः पश्यानि मातः प्रवरान् गुरुंस्ते कारुण्यतो मां सुपथा नयन्तु सत्सङ्गसम्भावितचित्तवृत्तिर्भवानि ते देवि नमः प्रसीद। ॐ श्रीमात्रे नमः। सर्वमङ्गलमाङ्गल्ये शिवे सर्वार्थसाधिके शरण्ये त्र्यम्बके गौरी नारायणि नमोऽस्तु ते।